आत्मा सम श्री भगवान उवाच अनाश्रितः कर्म फलम् कार्यं कर्म करोति यः स संन्यासी च योगी च। श्री भगवानुवाच अनाश्रितः कर्म फलम् कार्यं कर्म करोति यः स संन्यासी च योगी च न निरीक्षन्न चाक्रियः यं संन्यासमिति प्रावुः योगं तं विद्धि पाण्डव नाह्य संन्यस्तसंकल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमःकारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्म स्वजनुसज्जते सर्वसंकल्पसंन्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसाधयेत् आत्मैव यत्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मसमाहितः शीतोष्णसुखदुःखेषु तदा मानपमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टास्मकाञ्चनः शृहुन्मित्रार्युदासीना मध्यस्थद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। Here I think I have to read in one line. I'm sorry, madam. I'll read it again. सुहृन्निमृत्यार्युदासीनमध्यस्तद्वेषबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगियुञ्जीत सततम् आत्मानं रहसि स्थितः एकाकियत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युच्छ्रित्रं श्रितं नातिनि नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्या योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्च नवलोकयन् प्रशान्तात्मविगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्छित्तः युक्त आसीतमत्परः
युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः दुःखः यथा विनयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्तः नीङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यत्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्यद्दुःखसंयोग संयोगावियोगं योगसंज्ञितम् सनिश्चयेन योक्तव्यः योगो निर्भिन्नचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वनशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैशनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं येनम् योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजेत्यैकत्वमास्थितः सर्वधा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन
एतस्याहं न पश्यामि चञ्चलत्वा स्थितं स्थिरां चञ्चलं हि मनः कृष्ण भ्रमाति बलवद्धुडं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गुह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः शक्यो वाप्तुमुपायतः अर्जुन उवाच अयथि श्रद्धया पेतः योगच्छलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति तच्छिन्नो भयनी बिभ्रस्तः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति एतान्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः वधन्यः संशयस्यास्य चेत्ता नह्युपपद्यते श्रीभगवानुवाच पादने वेहनामुद्रा विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गितं तात गच्छति प्राप्य पुण्यकृतां लोकान् दुषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगम् लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य श्रद्धब्रह्मति वर्धते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किञ्चिदीभिः अनेक जन्म संसिद्धः ततो याति परां गतिं तपस्विभ्यो दिखो योगी ज्ञानिभ्योऽपि मतोधिगः दिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समेयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णा अर्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः।